इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्य वार्ताः। कम्बोडियाया नरेशः नोरोदोमन सिहामोनी अद्य राष्ट्रपतिना द्रौपदी मुर्मूवर्यया प्रधानमन्त्रिणा नरेन्द्रमोदिना च साकं द्विपक्षीयोपवेशने करिष्यति। रिजर्वबैंकेन प्रोक्तं यत् वर्तमान वित्तवर्षे मुद्रास्फीतिः सततं प्रवर्तमाना भविष्यति। जम्मूकश्मीरे बसयान दुर्घटनायां 10 जनाः मृताः, 55 जनाः च व्रणिताः। दक्षिणपश्चिम प्राविड सम्पूर्णं अण्डमान निकोबार द्वीपसमूहं सम्प्राप्तम्। अपि च आईपीएल क्रिकेट श्रृंखलायां निर्णायक स्पर्धा चेन्नई सुपर किंग्स दलेन विजिता। अथ वार्ताः विशदीकृत्य। अद्य राष्ट्रपति भवने कम्बोडिया देशस्य नरेशस्य नोरोदोमन सिहामोनी वर्यस्य स्वागत सभा विहिता। अस्मिन् अवसरे राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रीय मन्त्रिणः, अन्ये गणमान्य जनाः च तस्य परिचयं प्राप्तवन्तः। कम्बोडिया देशस्य नरेशः नोरोदोम सिहामोनी राष्ट्रपति द्रौपदी मुर्मू वर्यया प्रधानमन्त्रिणा नरेन्द्र मोदिना च सह द्विपक्षीय उपवेशने करिष्यति। उपराष्ट्रपतिः जगदीप धनखड़ः, विदेशमन्त्री एस जयशंकरः च तेन सह मेलनं करिष्यतः। कम्बोडिया नरेशः त्रिदिवसीय भारत यात्रायां नवदिल्लीं सम्प्राप्तः। तस्य स्वागतं विदेशराज्यमन्त्री राजकुमार रंजन सिंहेन कृतम्। भारत कम्बोडिया देशयोः राजनयिक सम्बन्धानां 70 वर्षपूर्तौ एषा यात्रा अस्ति। 55-19 शततमे वर्षे द्वयोः देशयोः मध्ये राजनयिक सम्बन्धाः स्थापिताः। कम्बोडिया नरेशस्य भारत यात्रा प्रायः 6 दशकानन्तरं भवति। पूर्वं वर्तमान कम्बोडिया नरेशस्य पिता 63-19 शततमे वर्षे भारतम् आगतः। प्रधानमन्त्री नरेन्द्रमोदी अवदत् यत् देशस्य सेवायां सर्वकारस्य नववर्षपूर्तौ सः विनम्रतया देशवासिनः प्रति आभारं प्रकटयति। 19-2000तमे वर्षे अस्मिन्नेव दिने प्रधानमन्त्रिणा नरेन्द्रमोदिना भाजपेति दलस्य नेतृत्वस्य प्रशासनस्य द्वितीय कार्यकालाय पदगोपनीयतायाः शपथवचनं स्वीकृतमासीत्। एकस्मिन् ट्वीट सन्देशे प्रधानमन्त्री अलिखत् यत् तेन स्वीकृतः प्रत्येकं निर्णयः पदक्षेपश्च सामान्यजनानां जीवन समुन्नेतुमिच्छया प्रेरितौ अवर्ततां। तेनोक्तं यत् विकसित भारतस्य निर्माणाय इतोप्यधिकं परिश्रमं वयं करिष्यामः। प्रधानमन्त्री निज ट्विटर पृष्ठे एकस्य अन्तर्जालपटलस्य विवरणमपि प्रास्तौत् यस्मिन् विगतेषु नववर्षेषु देशस्य विकासयात्रा प्रदर्शितास्ति। अमुना जनाः तत् अन्तर्जालपटलं द्रष्टुम् अध्यर्थिताः, येन जनाः प्राशासनिक योजनानां लाभम् अवाप्तुं साहाय्यं प्राप्स्यन्ते। भाजपेति दलाध्यक्षः जेपी नड्डा नरेन्द्रमोदी सर्वकारस्य नववर्षाणि सेवायाः, सुशासनस्य, निर्धनकल्याणस्य च समयं प्रावोचत्। अपि च अस्मिन् अवधौ राष्ट्रिया सुरक्षा, आत्मनिर्भरता, जगति भारतस्य स्थितिः, आर्थिकं सशक्तिकरणं, अन्यक्षेत्रेषु च ऐतिहासिकोपलब्धयः प्राप्ताः। श्रीनड्डा ट्वीट सन्देशे अलिखत् यत् सम्प्रति एतत् सुनिश्चीयते यत् सर्वकारस्य कल्याणकारिण्यः योजनाः अन्तिमपंक्तौ स्थितेषु जनेषु यावत् प्राप्नुयुः। रिजर्वबैंकेन प्रोक्तं यत् मुद्रास्फीतेः आपीडम् अपाकर्तुं प्रयासानां मध्ये अस्मिन् वर्षे भारतस्य आर्थिकवृद्धिः सततम् अनुमीयते। रिजर्वबैंकस्य वार्षिक प्रतिवेदनानुसारम् आर्थिकनीतिषु मूल्येषु सुदृढवृत्तीयक्षेत्रे प्राशासनिक व्ययस्य गुणवत्तायां नीतिगतबलेन देशस्य आर्थिकवृद्धिः सततं भविष्यति। रिजर्वबैंकस्य वार्षिक प्रतिवेदनानुसारं मौद्रिकनीतिं निर्धारितलक्ष्यं स्थापयितुम् आर्थिकवृद्धौ च साहाय्यं प्रदानमस्ति। जम्मूकश्मीरे अद्य संजातायाम् एकस्यां मार्गदुर्घटनायां 10 जनाः मृताः, 55 जनाः च व्रणिताः।
एषा दुर्घटना झाजरकोटली क्षेत्रे दुरापादिता। एतत् बसयानं कटरा मार्गस्थात् शेतोः उपत्यकायां घाट्यां निपतितः। अवधेयं यत् बसयानमिदं अमृतसरात् कटरानगरं प्रति गच्छति स्म। घटनायाः अनन्तरमेव तत्रत्यैः नागरिकैः आरक्षिबलं सूचितम्। राष्ट्रपतिः द्रौपदी मुर्मुः, जम्मूकश्मीरस्य राज्यपालः मनोज सिन्हा च अस्यां दुर्घटनायां शोकं प्रकटितवन्तौ। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः गोवा राज्यस्य स्थापना दिवसावसरे राज्यस्य जनान् प्रधावनानि प्रदत्तवती। एकस्मिन् ट्वीट सन्देशे राष्ट्रपतिः अलिखत् यत् गोवा राज्यं निज प्राकृतिक सौन्दर्याय, मनमोहक समुद्रतटेभ्यः, मेलन नैपुण्य जनेभ्यः, विशेष संस्कृतये च ज्ञायते। उपराष्ट्रपतिः जगदीप धनखड़ः, प्रधानमन्त्री नरेन्द्र मोदी च राज्यस्थापनावसरे गोवावासिभ्यः शुभकामनाः प्रदत्तवन्तौ। दक्षिणपश्चिम प्राविट अद्य सम्पूर्ण बंगालखात्यां, सम्पूर्णे अण्डमान निकोबार द्वीप समूहे च सम्प्राप्तम्। आकाशवाण्या सह संवादे ऋतुविज्ञान विभागस्य वरिष्ठः वैज्ञानिकः डॉ आर के जेनामणि अवोचत् यत् आगामिने दिनद्वये दिनत्रये च पश्चिमोत्तर भारते धूलिपूर्ण वायु वर्षा च अनुमीयते। केन्द्रीय गृहमन्त्री अमितशाहः मणिपुरे साम्प्रदायिक हिंसायाः कारणेन उत्पन्नां स्थितिं नियन्त्रितुं इम्फालनगरे सम्बन्धितैः पक्षैः सह सभाः आयोजयति। श्रीशाहः गतरात्रौ इम्फालनगरं सम्प्राप्तः। तेन सह गृहसचिवः, इंटेलिजेंस ब्यूरो इत्यस्य निदेशकः च स्तः। गृहमन्त्री अद्य प्रातः इम्फालनगरे सप्त महिला संस्थानां प्रमुखैः सह संवादम् अकरोत्। तदनन्तरं सः महोदयेन नागरिक संघटनानां नेतृभिः, प्रतिनिधिभिश्च साकं मुख्यमन्त्री सचिवालये उपवेशनं कृतम्। रक्षामन्त्री राजनाथसिंहः ह्यः नाइजीरिया देशस्य राजधानी अबुजा नगरे भारतीय समुदायेन सह वार्तालापं कृतवान्। सः भारतस्य द्रुतगत्या वर्धमानायाः अर्थव्यवस्थायाः विषये सर्वकारस्य प्रगतिशील प्रयत्नेन वैश्विकस्तरे भारतस्य वर्धमानस्थितिविषये च चर्चां कृतवान्। श्रीनाथसिंहेन नाइजीरिया देशे भारतीय समुदायस्य सकारात्मक योगदानाय प्रशंसा कृत्वा विश्वासः प्रकटितः। राजनाथसिंहेन आत्मनिर्भरतायां सर्वकारेण विषये ध्यानाकर्षणाय मेक इन इंडिया, मेक फॉर द वर्ल्ड इत्यनयोः उद्देश्यं प्राप्तुं रक्षानिर्यातेषु महती प्रगतिः कृता इति उल्लेखितम्। सः सशस्त्रसैन्यबलानां क्षमतायाः प्रशंसाम् अकरोत्। तदनन्तरं भारतीय उच्चायुक्तेन आयोजिते रात्रिभोजे श्रीराजनाथसिंहः नाइजीरिया देशस्य मुख्यन्यायाधीशेन, कार्यवाहक रक्षामन्त्रिणा च साकं वार्तालापं कृतवान्। आईपीएल क्रिकेट स्पर्धामालिकायां गतरात्रौ क्रीडिता निर्णायकस्पर्धा चेन्नई सुपरकिंग्स दलेन विजिता। गतवर्षस्य विजेत्री गुजरात टाइटन्स दलं चेन्नई दलेन पञ्चक्रीडकाणां सुरक्षापूर्वकं पराजितम्। चेन्नई दलेन एषा श्रृंखला पञ्चमोऽयम् अवसरः वर्तते यदा विजिता। अन्ते मुख्यवार्ताः पुनरेकवारम्। कम्बोडियायाः नरेशः नरोदोम सेहामोनी अद्य राष्ट्रपतिना द्रौपदी मुर्मुवर्यया प्रधानमन्त्रिणा नरेन्द्रमोदिना साकं द्विपक्षीय उपवेशने करिष्यति। रिजर्वबैंकेन प्रोक्तं यत् वर्तमान वित्तवर्षे मुद्रास्फीतिः सततं प्रवर्तमाना भविष्यति। जम्मूकश्मीरे बसयान दुर्घटनायां 10 जनाः मृताः, 55 जनाः च व्रणिताः। दक्षिणपश्चिम प्राविट सम्पूर्णम् अण्डमान निकोबार द्वीपसमूहं सम्प्राप्तम्। अपि च आईपीएल क्रिकेट श्रृंखलायां निर्णायक स्पर्धा चेन्नई सुपरकिंग्स दलेन विजिता।